श्रीमहाकालभैरवाष्टकम्। यं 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 यक्षरूपं दशदिशि विदितं भूमिकम्पायमानम् सं सं संहारमूर्तिं शिरमुकुटजटाशेखरं चन्द्रबिम्बम् दं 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 दीर्घकायं विकृतनखमुखं चोर्ध्वरोमं करालम् पं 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 पापनाशं प्रणमत सततं भैरवं क्षेत्रपालम् रं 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 रक्तवर्णं कटिकटिततनुं त्रेक्षरष्ट्राकरालम् गं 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 घोषघोषं गग गग घटितं घर्जरं घोरनादम् कं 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 कालपाशं धृक् धृक् घटितं ज्वालितं कामदाहम् तं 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 दिव्यदेहं प्रणमत सततं भैरवं क्षेत्रपालम् लं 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 वदन्तं लललललितं दीर्घजिह्वाकरालम् धूं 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 प्रवर्णं स्फुटविकटमुखं भास्करं हेमरूपम् रुं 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 रुण्डमालं रवितमनियतं ताम्रनेत्रं करालम् नन्नन्नग्नभूषं प्रणमत सततं भैरवं क्षेत्रपालम् वं वं वायुवेगं नतजनसदयं ब्रह्मसारं परन्तम् खं खं खड्गहस्तं त्रिभुवनविलयं भास्करं हेमरूपम् चञ्चलित्वा चल चल चलिता चालितं भूमिचक्रम् मं मं मायिरूपं प्रणमत सततं भैरवं क्षेत्रपालम् शं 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 शङ्खहस्तं शशिकरधवलं मोक्षसम्पूर्णतेजम् मं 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 महान्तं कुलमकुलकुलं मन्त्रगुप्तं सुनित्यम् यं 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 भूतनाथं किलि किलि किलितं बालकेलिप्रदहानम् आम् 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 आन्तरिक्षं प्रणमत सततं भैरवं क्षेत्रपालम् खं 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 खड्गभेदं विषममृतमयं कालकालं करालम् क्षं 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 क्षिप्रवेगं दह दह दहनं तप्तसन्देप्यमानम् हौं हौं हौङ्कारनादं प्रकटितगहनं गर्जितैर्भूमिकम्पम् बं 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 बाललीलं प्रणमत सततं भैरवं क्षेत्रपालम् सं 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 सिद्धियोगं सकलगुणमखं देवदेवं प्रसन्नम् पं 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 पद्मनाभं हरिहरमयनं चन्द्रसूर्याग्निनेत्रम् ऐं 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 ऐश्वर्यनाथं सततभयहरं पूर्वदेवस्वरूपम् रौं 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 रुद्ररूपं प्रणमत सततं भैरवं क्षेत्रपालम् हं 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 हंसयानं हसितकलहकं मुक्तयोगाट्टहासम् धन् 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 नेत्ररूपं शिरमुकुटजटाबन्धबन्धाग्रहस्तम् तन् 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 कालनादं त्रिदशलटलटं कामगर्वापहारम् भ्रूं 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 भूतनादं प्रणमत सततं भैरवं क्षेत्रपालम् भैरवं क्षेत्रपालम्।